गणपति शांति शिवदेवा शांति ब्रह्मा शांति सर्वगुण शांति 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 दीक्षित हेता समीयसे ततो नो भयंकुरु सन्ना गुरु प्रजाभिभयन्ना पशुभ्यासु शांत सर्वरिष्ट शांति भवन श्रीमन महालाद्वित नम लक्ष्मीनारायण भरमा उमा महेश्वर भरमा बाण हिरण्य भरमा श्री पुरंद्र भरमा मातृपितृचरण कमले भरमा अष्ट देवता भरमा कुलदेवता भरमा स्थान देवता भरमा ग्राम देवता भरमा वास्तु देवता भरमा सर्व देव भरमा सर्व ग्राम भरमा सिद्धि बुद्धि सहिताय श्रीमन महालाद्वित नम सुमुखस्य ग्रंथस्य कपिलो गणका लंबोदरश्च विकटो विघ्ननाशो विनायका धूम्रकेतुराध्यक्षो बालचन्द्रो गजानन द्वादशैतानि नामानि यापरेषु विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य जायते। शुक्लां वरदं देवं सस्यवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् विघ्नोपशान्ते। अभयसुदासिद्ध्यर्थं पूजितो या सुरासुरे सर्वविघ्नर्थस्मै गायत्रीते नमः। मङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोस्तुते। सर्वदा सर्वकालेषु नास्ते श्याममङ्गलमे सामृतेस्तु भगवान् मङ्गलाय तनमरे तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय येषां।